ଜୟ ଜଗନ୍ନାଥ ଦର୍ଶକ ବନ୍ଧୁ, ସମଗ୍ର ବିଶ୍ୱର ମଙ୍ଗଳ କାମନା କରିବା ସହିତ ୟୁଟ୍ୟୁବର ସମସ୍ତ ଦର୍ଶକମାନଙ୍କୁ ମୋର ନମସ୍କାର। ପ୍ରିୟ ଦର୍ଶକ ବନ୍ଧୁ, ପ୍ରତ୍ୟେକ ଦିନ ଘରେ ଠାକୁର ପୂଜା କରିସାରିବା ପରେ ଏହି ମନ୍ତ୍ରକୁ ପାଠ କରି ପ୍ରଭୁଙ୍କ ପାଖରେ କ୍ଷମା ପ୍ରାର୍ଥନା ମାଗି ନିଅନ୍ତୁ। ମୂକଂ କରୋତି ବାଚାଳଂ ପଙ୍ଗୁଂ ଲଙ୍ଘୟତେ ଗିରିମ୍ ଯତ୍କୃପା ତମହଂ ବନ୍ଦେ ପରମାନନ୍ଦ ମାଧବଂ। ନମୋ ବ୍ରହ୍ମଣ୍ୟ ଦେବାୟ ଗୋବ୍ରାହ୍ମଣ ହିତାୟ ଚ ଜଗଦିତାୟ କୃଷ୍ଣାୟ ଗୋବିନ୍ଦାୟ ନମୋ ନମଃ। ଆକାଶାत् ପତିतं ତୋୟं ଯଥା ଗଚ୍ଛତି ସାଗରं ସର୍ବଦେବ ନମସ୍କାରः କେଶବଂ ପ୍ରତି ଗଚ୍ଛତି। ଶାନ୍ତାକାରं ଭୁଜଗଶୟनं ପଦ୍ମନାଭं ସୁରେଶं ବିଶ୍ୱାଧାରं ଗଗନସଦୃଶं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। पापोऽहं पापकर्माहं पापात्मा पापसम्भवः त्राहि मां पुण्डरीकाक्ष सर्वपापहरो हरिः सर्वक्लेशहरो हरिः सर्वदुःखहरो हरिः। मन्त्रहीनं क्रियाहीनं भक्तिहीनं जनार्दनो यत्पूजितं मया देव परिपूर्णं तदस्तु मे। आवाहनं न जानामि न जानामि विसर्जनं पूजा चैव न जानामि क्षमस्वं परमेश्वरः। अन्यथा शरणं नास्ति त्वमेवं शरणं मम तस्मात् कारुण्यभावेन रक्ष मां परमेश्वरः। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। स्वस्ति प्रजाभ्यो परिपालयन्तु न्यायेण मार्गेण मही महिषा। गोब्राह्मणेभ्यो शुभमस्तु नित्यं लोका समस्ता सुखिनो भवन्तु। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मां कश्चित् दुःखभाग् भवेत्। हरि ओम। शान्तिः शान्तिः शान्तिः। ପ୍ରିୟ ଦର୍ଶକ ବନ୍ଧୁ, ପ୍ରତ୍ୟେକ ଦିନ ଘରେ ଠାକୁର ପୂଜା କରିସାରିବା ପରେ ଏହି ମନ୍ତ୍ରକୁ ପାଠ କରି କ୍ଷମା ପ୍ରାର୍ଥନା କରନ୍ତୁ ଏବଂ ଯଦି ଏ ଭିଡ଼ିଓଟି ଆପଣଙ୍କୁ ଭଲ ଲାଗୁଥାଏ, ତାହେଲେ ଲାଇକ୍ କରନ୍ତୁ, ସେୟାର କରନ୍ତୁ। ଏବଂ ଆମ ଚ୍ୟାନେଲକୁ ସବସ୍କ୍ରାଇବ୍ ମଧ୍ୟ କରନ୍ତୁ। ତ କମେଣ୍ଟରେ ସମସ୍ତେ ଜୟ ଜଗନ୍ନାଥ ବୋଲି ଲେଖନ୍ତୁ। ଜୟ ଜଗନ୍ନାଥ, ଜୟ ଜଗନ୍ନାଥ, ଜୟ ଜୟ ଜଗନ୍ନାଥ।